देहे तिष्ठतिमामके पोषणात् पञ्चगव्यस्य तत्रैज्ञेवेन्दनम् शिशुकविः श्रीरोभताहुतः राजन्तरीयते तव ज्योतिर्शक्तयः प्रोवा सर्वावस्थान् गतोऽभिव विस्मरे पण्डरेकाक्षं सभाभ्यान्तरशक्तिः देहे तिष्ठतिमामके प्रोक्षणं पञ्चगव्यस्य दहत्यग्निर्वेन्दनम् सहस्रशीर्षो पुरुषः सहस्राक्षः सहस्रपाद समूलं विश्वतो हत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्चभव्यं कृतां तत्त्वश्रेषाः यन्नेनाधिरोहते एतावानस्य महिमा अबोधाय विष्णुपूरुषः आहोस्य विश्वाभूतानि कृपादस्यामृतं दिवि कृपारोपमदे पुरुषः आहोस्येह भवात्मनः ततो विश्वं व्यक्रामत साशनादशने अभि तस्माद् विराडजायत यादो अभिपूरुषः जातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासेनाद्यम् ग्रीष्म इत्म शरद्रविः सप्तास्यासन्वरितयः त्रिसप्तसमितकृताः देवानित्यज्ञन्दन्वानाः भवत्नं पुरुषं वशं त्रयज्ञं वरहिषभोक्षन् पुरुषं जातमग्रतः येन देवायजन्व साध्यार्षयश्चये तस्मात् विज्ञात् सर्वभूतः सप्तमृषराज्यं कुशोस्राश्चक्रयमाभ्यान् आरण्यान् ग्राम्याश्चये तस्मात् विज्ञात् सर्वभूतः तस्मादिज्ञे चन्द्रारुंशयज्ञे तस्मात् यस्तस्मात् जायत तस्मादश्वा अजायन्त एके चोभयाततः गावो अयज्ञे तस्मात् जाता अजावयः यत्पुरुषं विशदवो प्रतिभाविषल्पयन् मुखन्दिवस्य वो बाहो तावो रूपादारुच्यते ब्राह्मणो सम्भवासीत् बाहोराजन्यकृतः पूर्वोदरस्य याजयिष्यः प्रजागं शूद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुर्जायत नाभ्यः आसीदन्तरिक्षं शेषाद्यो समवर्तत तद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकानमकल्पयन् वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्त्वपारे सर्वाणि रूपाणि विचित्रधीरः नामानि तत्त्वानि वदन्त्यास्ते दाता पुरस्तादिमुदाजहार शक्रः प्रविद्वान् रजतस्त्रः त्वमेवं विद्वान् हृदयः भवति नान्यः पन्थः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् यहनाकं महिमानस्य दन्ते यत्र पूर्वे साध्या सन्ति देवाः समवर्ततानि तस्य त्वत्ता विदधद्रूपमेति तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् हृदयः भवति नान्यः
पन्था विद्यते यनाय प्रजापतिश्चरति अन्तः अजायमानो बहुधा विजायते तस्य लीला परिजानन्ति योनिम् परीचीनां पदविच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुजं ब्राह्मं जनयन्तः देवाग्रे तदब्रवन् कस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वहे एष ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि अश्विनौ गात्रम् इष्टं मर्षाण अमं मर्षाण सर्वं मर्षाण तच्छंयोरावृणीमहे गालिं यज्ञाय गालिं यज्ञपतये देवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्दिगातभेषजं शन्नो अस्तु द्विपदे ॐ शान्ति शान्ति शान्तिः विश्वाक्षं विश्वशम्भवं विष्णुनारायणं देववक्षरं परमं पदं विश्वतः परमानन्दं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पदं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यच्च किञ्चिच्च तत्सर्वं दृश्यते श्रोयते अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमप्यदन्तमिदं समुद्रेन्दं विष्णुसम्भुवं त्वद्वदोषप्रतीकाशकं हृदयन्ताप्यतोकं ततो नित्यारुपस्यां प्रेमाभ्यामुपरितिष्ठति बालमालाकुलं भाते विश्वस्यायतनं महतं सन्ततं शिलाविस्फुलं पद्याकोशसन्निधं तस्यां ते सुशिलकं सूक्ष्मं तस्मिन् प्रतिष्ठितं तस्य मध्ये महालक्ष्यर्विश्वाक्षर्विश्वतोमुखः सोक्तभ्रमणमनरिष्टं नाहारमजरक्तरिः निर्यकोर्ध्वजस्यायेरस्मयस्तस्तसम्पदा सदाभिर्विस्वन्देहमापादकमस्तकः तस्य मध्ये वह्निशिवा अनीयोर्ध्वारुवस्थितः नीलो मध्यस्तारितरिलेखे भवास्वरः देवारजोगभक्तन्ये पीतामास्वस्ति नो भवान् तस्याः शिवाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म सविरस्सहस्रेन्द्रस्तोक्षः परमस्वराट् कृतं सत्यं परब्रह्म पुरुषं कृष्णमिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् मम मातुः शिवगोत्रायाः जन्म नाम्याः मरणदिनात् आरभ्य तृतीये अहमि जन्म प्रभृति एतत् मरण पर्यन्तं बाल्य कौमार यौवन वार्धकेषु ज्ञानतः अज्ञानतश्च संभावितानां महापातक उपपातक चतुष्टय समरूप पातकानां
ಸಂಕಲೀಕರಣಾನಾಂ ಮಲನೀಕರಣಾನಾಂ ಅಪಾತ್ರೀಕರಣಾನಾಂ ಕಾಲಿಕ ವಾಚಕ ಮಾನಸಿಕ ಸಾಂಸರ್ಗಿಕ ಸ್ಪೃಷ್ಟ ಅಸ್ಪೃಷ್ಟ ಸಕಲ ದುಷ್ಕರ್ಮ ಕೃತ ಪಾಪ ನಿವಾರಣ ಅರ್ಥಂ ಮರಣಕಾಲೇ ದಕ್ಷಿಣಾಯನ ಮರಣಕಾಲೇ ಸ್ಥಿರವಾದ ಮರಣ ದೋಷ ನಿವಾರಣ ಅರ್ಥಂ ಊರ್ಧ್ವೋಚ್ಚಿಷ್ಟ ಅಧೋಚ್ಚಿಷ್ಟ ಅಂತರ ಮರಣ ಅಸ್ನಾನ ಮರಣ ಶವ ಕಟ್ವ ಮರಣಾದಿ ಸಮಸ್ತ ದೋಷ ಪರಿಹಾರ ಅರ್ಥಂ ಔತ್ವ ದೈಹಿಕ ಕರ್ಮಾಧಿಕಾರ ಯೋಗ್ಯತಾ ಸಿದ್ಧ್ಯರ್ಥಂ ಯಥಾಶಕ್ತಿ ಹಿರಣ್ಯದಾನಂ ಕರಿಷ್ಯೆ ಅಂತಹ ತಾಯಿಗಳು ಮರಣ ಆದಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ಯಾವುದೇ ವಿಧವಾದಂತಹ